अश्विनायज्वरीरिषोद्रवत्माणी शुभस्पति पुरुभुजाचनस्य तम् अश्विना पुरुदं शशानराशवीरया धिया धिष्ण्यावनतङ्गिराः दस्रायुवाकवः सुताना सत्या वृक्तवर्हिषः आयातं रुद्रवर्तनी इन्द्रायाहि चित्रभानो सुता इमे त्वायवाः अन्वेभिस्तना पूतासाः इन्द्रायाहि धिये शितो विप्रजोतः सुतावतः उपब्रह्माणि वाघताः इन्द्रायाहि तोतुजान उपब्रह्माणि हरिवः सुते दधिष्वनश्चनाः ओमाशश्चर्षणि धृतो विश्वे देवास आगता दाश्वांसो दाशुषः सुतम् विश्वे देवासो अप्तुरः सुतमागन्ततोर्णयः उस्रा इव स्वसराणि विश्वे देवासो अस्रिध एहिमायासो अद्रुहाः मेधञ्जुषन्तवह्नयः पावकानः सरस्वती वाजेभिर्वाजिनीवति यज्ञं वष्टुधिया वसुः चोदयित्री सोनृतानां चेतन्ति सुमतीनां यज्ञं दधे सरस्वती महो अर्णः सरस्वती प्रचेतयति केतुना धियो विश्वा विराजति हरिः ओम्।